अथ चतुर्दशोऽध्यायः सूत उवाच संप्रस्थिते द्वारकायां विष्णौ बन्धुदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं व्यतिताः कतिचिन्मासाः तदा नायात् ततोऽर्जुनः ददर्श घोररूपाणि निमित्तानि कुरुद्वहः कालस्य च गतिं रौद्राम् विपर्यस्तत्तु धर्मिणः पापीयसीं नृणां वार्ताम् क्रोधलोभानृतात्मनां जिह्मप्रायं व्यवहृतं शाट्यमिश्रं च सौहृदं पितृमातृसुहृद्भ्रातृ दम्पतीनां च कल्कणं निमित्तान्यत्यरिष्टानि काले त्वनुगते नृणां लोभाद्यधर्मप्रकृतिम् दृष्ट्वोवाचानुजं नृपः युधिष्ठिरोवाच सम्प्रेषितो द्वारकायां जिष्णोर्बन्धुदृक्षया ज्ञातुं च पुण्यश्लोकस्य कृष्णस्य च विचेष्टितं गता सप्ताधुना मासा भीमसेन तवानुजः नायाति कस्य वा हेतोः नाहं वेदेदमञ्जसा अपि देवर्षिणादिष्टः सकालोऽयमुपस्थितः यदात्मनोऽङ्गमाक्रीडं भगवान् उत्सिसृक्षति यस्मानः सम्पदो राज्यं दाराः प्राणाः कुलं प्रजाः आसन् सपत्नविजयो लोकाश्च यदनुग्रहात् पश्योत्पातान्नरव्याघ्र दिव्यान् भौमान् सदैविकान् दारुणान् शंसतो दूरात् भयं नो बुद्धिमोगनम् उर्वक्षी भावो मह्यं स्फुरन्त्यङ्ग पुनः पुनः वेपथुश्चापि हृदये आराधास्यन्ति विप्रियम् शिवैशोऽत्यन्तमादित्यम् अभिरौत्यनलानना मामङ्गसारमेयोऽयम् अभिरेभत्यभिरुवत् शस्ताः कुर्वन्ति मां सव्यं दक्षिणं पशवोपरे वाहांश्च पुरुषव्याघ्र लक्षये रुदतो मम मृत्युदूतः कपोतोऽयम् उलुकः कम्पयन्मणः प्रत्युलूकश्च पुप्पाणैः अनिद्रौ शून्यमिच्छतः धूम्रादिशः परिदयः कम्पते भूस्सहाद्रिभिः निर्घातश्च महांसात् साकं शस्तनयित्नुभिः वायुर्वाति करस्पर्शो रजसा विसृजंस्तमः असृग्वर्षन्ति जलदा बीभत्समिव सर्वतः सूर्यं हतप्रभं पश्य ग्रहमर्दं मितो दिवि ससङ्कुलैर्भूतगणैः ज्वलिते इव रोदसी नद्यो नदाश्च शुभिताः सरांसि च मनांसि च न ज्वलत्यग्निभिर्यज्ञैराज्येण कालोऽयं किं विधास्यति न पिबन्ति स्तनं वत्सा न दुह्यन्ति च मातरः रुदन्त्यश्रुमुखा गावो न हृष्यन्ति ऋषभा व्रजे देवतानि रुदन्तीव स्विद्यन्ति उच्छलन्ति च इमे जनपदा ग्रामाः पुरोद्यानकराश्रमाः भ्रष्टश्रियो निरानन्दाः किमघं दर्शयन्ति नः मन्य एतै महोत्पापैः नूनं भगवतः पदैः अनन्यपुरुषश्रीभिः हीना भूर्हत सौभगा इति चिन्तयतस्तस्य दृष्ट्वारिष्टेन चेतसा राज्ञः प्रत्यागमत् ब्रह्मन् यदुपुर्याः कपिध्वजः तं पादयो निपतितम् अयथा पूर्वमातुरम् अधो वदनम् अब्बिन्दून् सृजन्तं नयनाब्जयोः विलोक्योद्विग्नहृदयो विच्छायम् अनुजं नृपः पृच्छति स्म सुहृन्मध्ये संस्मरन्नारदेरितं युधिष्ठिर उवाच कच्चिदानर्थपुर्यां नः स्वजना सुखमासते मधुभोज दशार्हार्ह सात्वदान्धकवृष्णयः शूरो मातामहः कच्चित् स्वस्त्यास्ते बाधमारिषः मातुलसानुजः कच्चित् कुशल्यानकदुन्दुभिः
सप्तस्वसारस्तत्पत्न्यो मातुलान्यस्सहात्मजाः आसते सस्नुषाः क्षेमं देवकी प्रमुखा स्वयं कच्चिद्राजा हुको जीवति असत्पुत्रोऽस्य चानुजः हृदि कस्ससुतो क्रूरो जयन्त गतसारणाः आसते कुशलं कच्चित् ये च शत्रुजिदादयः कच्चिदास्ते सुखं रामो भगवान् सात्वतां प्रभुः प्रद्युम्नः सर्ववृष्णीनां सुखमास्ते महारथः गम्भीररयो अनिरुद्धो वर्धते भगवानुत सुषेणश्चानुदेष्णश्च साम्बो जाम्बवती सुतः अन्ये च काष्णिप्रवराः सपुत्रा ऋषभादयः तथैवानुचरा शौरेः श्रुतदेवोद्धवादयः सुनन्दनन्दशीर्षन्या ये चान्ये सात्वदर्शभाः अपि स्वस्त्यासते सर्वे रामकृष्णभुजाश्रयाः अपि स्मरन्ति कुशलम् अस्माकं बद्धसौहृदाः भगवानपि गोविन्दो ब्रह्मण्यो भक्तवत्सलः कच्चित्पुरे सुधर्मायां सुखमास्ते सुहृद्भृतः मङ्गलाय च लोकानां क्षेमाय च भवाय च आस्ते यतुकुलाम्बोधौ आद्योऽनन्तसखः पुमान् यद्बाहुदण्डगुप्तायां स्वपुर्यां यदवोर्जिताः क्रीडन्ति परमानन्दं महापौरुषिका इव यत्पादशुश्रूषणमुख्यकर्मणा सत्यादयो द्वयष्टसहस्रयोषितः निर्जित्य सङ्ख्ये त्रिदशां सदाशिशो हरन्ति वज्रायुधवल्लभोचिताः यद्बाहुदण्डाभ्युदयानुजीविनो यदुप्रवीरा ह्यकुतो भयामुहुः अधिक्रमन्त्यङ्घ्रिभिरावृताम्बलात् सभां सुधर्मां सुरसत्तमोचिताम् कच्चित्ते अनामयन्तात् भ्रष्टतेजा विभासि मे अलब्धमानो अवज्ञातः किं वा तात् चिरोषितः कच्चिन्नाभिगतो भावैः शब्दादिभिरमङ्गलैः न दत्तमुक्तमर्तिभ्य आशया यत्प्रतिश्रुतम् कच्चित्त्वं ब्राह्मणं बालं गांवृद्धं रोगिणं स्त्रियं शरणोपसृतं सत्त्वं नात्याक्षीः शरणप्रदः कच्चित्त्वं नागमो गम्यां गम्यां वासकृतां स्त्रियं पराजितो वाथ भवान् नोतमैनासमैः पतिः अपि स्वित्पर्यभुङ्क्तास्त्वं सम्भोज्यान् वृद्धबालकान् जुगुप्सितं कर्म किञ्चित् कृतवान्न यदक्षमं कच्चित्प्रेष्टतमेनाथ हृदयेनात्मबन्धुना शून्योऽस्मि रहितो नित्यं मन्यसे ते अन्यथा न ऋक् श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्दा गोविन्दा सद्गुरुनात्महराज की जय।